तथापि तरुणातपं करुणया हरन्ति नृणाम् अभङ्गुरतनुत्विषां वलयिता शतैर्विद्युतां लिन्दगिरिनन्दिनी तटसुरद्रुमालम्बिनी मदीयमतिचुम्बिनी भवतु कापि कादम्बिनी। रसगंगाधरस्य प्रथमानने अभिनवगुप्तसम्मतं यद् रसस्वरूपं वर्तते तेन सम्बद्धः ग्रन्थः विचार्यमाणः अस्ति। तत्र समुचित ललित इत्यारभ्य रत्यादिरेव रसः इति या महती पंक्ति वर्तते, महद्वाक्यं यदस्ति तस्य अर्थः प्रतिपादितः। पुनः अग्रे रसगंगाधर कृता काव्य प्रकाशस्य व्यक्तः सतैर्विभावाद्यैः स्थायी भावो रसः स्मृतः इति वाक्यम् उद्धृतम्। अस्मिन् वाक्ये व्यक्तः इति स्थायी भावस्य विशेषणं वर्तते। व्यक्त शब्दस्य अर्थः कृतः व्यक्ति विषयीकृतः। व्यक्तेः गोचरतां प्राप्तः यः वर्तते स्थायी भावः स रसः अस्ति। तर्हि जिज्ञासा जाता अत्र व्यक्ति शब्दस्य कोऽर्थः? तदा उक्तं व्यक्तिश्च भग्नावरणा चित्। चित् यत् वर्तते चैतन्यं यदस्ति तत् चैतन्यं यस्य आवरणं भग्नं आनंदांशस्य आवरकम् अज्ञानं विनष्टं सा भग्नावरणा चित् व्यक्ति ही अस्ति। तर्हि अर्थः जातः व्यक्तः अर्थात भग्नावरणया चिता गोचरीकृतः स्थायी भावः रसः वर्तते। पुनः अग्रे दृष्टान्तद्वारा प्रतिपादितं यत् यथा प्रदीपः शरावादिना पिहितः भवति आच्छादितः, किन्तु शरावादि रूपस्य आवरणस्य निवृत्तिः यदा भवति तदा प्रदीपः स्वयं प्रकाशते। स्वसन्निहितान् घटादि रूपान् पदार्थान् अपि प्रकाशयति। तथैव या चित् अस्ति यत् चैतन्यं वर्तते तत्र आनंदांशस्य आवरकं यत् अज्ञानम् अस्ति तदज्ञान रूपस्य आवरणस्य यदा विभावादि चर्वणया भंगः भवति तदा तच्चैतन्यं भग्नावरणं चैतन्यं भग्नावरणाचित् स्वयं प्रकाशते।
अंतःकरणगतं स्थायी भावम् अपि प्रकाशयति। न केवलं स्थायी भावम् अपितु विभावादिभिः विशिष्टं स्थायी भावम् प्रकाशयति। तदेव प्रतिपादितं यथा हि शरावादिना पिहितः दीपः तन्निवृत्तौ तस्य शरावादेः निवृत्तौ सन्निहितान् पदार्थान् प्रकाशयति स्वयं च प्रकाशते। एवं आत्मचैतन्यं विभावादि चर्वनया आवरण भंगे सति विभावादि संबलितान् रत्यादीन् प्रकाशयति। एते रत्यादयः विभावादि विशिष्टाः भवन्ति। ते रत्यादयः भग्नावरणया चिता प्रकाश्यन्ते। इत्थं भग्नावरणया चिता प्रकाश्यमानः विभावादि संबलितः स्थायी भावः रसः उच्यते। पुनः अग्रे प्रश्नः उदितः यत् प्रकाशनं बोधनं साक्षी चैतन्येनैव भवति। साक्षी चैतन्यम् अंतःकरणे विद्यमानान् स्थायी भावान् प्रकाशयति। अतः साक्षिणा एव अंतःकरण धर्माः भास्याः भवन्ति बोध्याः भवन्ति। अंतःकरण धर्माः वेदांत मते साक्षी चैतन्येनैव प्रकाश्या भवन्ति। अतः रत्यादयः अंतःकरणे एव भवन्ति। अतः साक्षिणा एव ते प्रकाश्यन्ते। अंतःकरण धर्माः साक्षिणा एव प्रकाश्यन्ते इति वेदान्तस्य सिद्धान्तः वर्तते। तदेव ग्रंथे उक्तम् अंतःकरण धर्माणां साक्षी भाष्यत्वाभ्युपगतेः। ये अंतःकरण धर्माः सन्ति रत्यादयः तेषां साक्षिणा एव प्रकाश्यत्वं साक्षिणा एव ते प्रकाश्याः सन्ति। मध्ये प्रमाणाकारा वृत्तिः न भवति इति स्वीकारः अस्ति वेदांत शास्त्रे। पुनः अग्रे प्रश्नः जातः रत्यादयः अंतःकरणस्य धर्माः सन्ति। अतः ते साक्षिणा एव भास्याः भवन्तु नाम। किंतु विभावादयः ये सन्ति ते तु बहिः सन्ति। शकुन्तलादयः ते तु अंतःकरणस्य धर्माः न सन्ति। अतः साक्षिणा एव शकुन्तलादयः सन्ति। तेपि वस्तुतः संस्कार रूपेण अंतःकरणे तिष्ठन्ति।
बाह्यानामेव शकुन्तलादीनां विभावादीनां उत्पत्तिः एवं च विनाशः भवति, किंतु बाह्य शकुन्तलादि ज्ञानजन्यः यः वर्तते संस्कारः सोऽन्तःकरणे तिष्ठति, किंच विभावादयोपि तत्र उत्पद्यन्ते। विभावादयः अपि शकुन्तलादयः तत्र भवन्ति। तत्र द्वौ दृष्टान्तौ प्रदर्शितौ। एकः दृष्टान्तः अस्ति यत् स्वप्ने तुर्गादयः अनुभूयन्ते। ते तुर्गादयः अश्वादयः वस्तुतः बहिः भवन्ति, किंतु संस्कार रूपेण तत्र तिष्ठन्ति। किंतु स्वप्नदशायां तेन संस्कारेण तुर्गादि संस्कारेण उपस्कृता या अविद्या वर्तते अंतःकरणे सा एव तुर्गादि रूपेण परिणमते। वेदांत दृशा तीसरः अवस्थाः सन्ति जागृति, स्वाप्निकी एवं च सुसुप्ति संबंधिनी सुसुप्ति। जागृत स्वप्न सुसुप्तयः अन्त्या तु चतुर्थी तुरीयावस्था भवति। तत्र अंतःकरणस्य सा वृत्तिः स्वप्नावस्था उच्यते, या इंद्रियेण उत्पन्ना न भवति। यस्याः अंतःकरण वृत्तेः गोचरः विषयः अंतःकरणे उत्पन्नाः स्वप्न तुर्गादयः भवन्ति। तुर्गादयः भवन्ति। स्वप्नस्य लक्षणं कृतम् अस्ति इंद्रियाजन्य विषय गोचरा परोक्षान्तःकरण वृत्त्यवस्था स्वप्नावस्था वर्तते। जागृत अवस्था या अंतःकरण वृत्ति ही अस्ति सा इंद्रियजन्या भवति, किंतु स्वप्नावस्था जा वर्तते अंतःकरण वृत्ति ही सा इंद्रियाजन्या भवति। एवं सा प्रत्यक्ष रूपा अपि वेदांत मते स्वीक्रियते। अपरोक्षा अस्ति और तस्याः वृत्तेः विषयाः स्वाप्निकाः तुर्गादयः भवन्ति। यथा अंतःकरणे उत्पन्नाः ये भवन्ति तुर्गादयः अश्वादयः, तेपि साक्षिणा एव
भास्याः स्वीक्रियन्ते यतो हि अंतःकरणे समुत्पन्नाः तुर्गादयः साक्षिणी एव अध्यस्ताः भवन्ति। साक्षी तच्चैतन्यं वर्तते यत् यस्य अंतःकरणम् उपाधिः भवति। प्रमातृचैतन्यं तु तद्भवति यस्य विशेषणम् अंतःकरणं भवति। पूर्वं प्रतिपादितं यत् कथं परिमित प्रमातृभावस्य प्रमोशे सति प्रमातृचैतन्यमेव साक्षी रूपेण प्रादुर्भवति, साक्षिणा एकी भवति। तो अंतःकरण धर्माः ये सन्ति ते वस्तुतः साक्षिणी अध्यस्ताः सन्ति। तर्हि साक्षिणा एव प्रकाश्याः। अतः स्वप्नतुर्गाः अपि अंतःकरणे एव उत्पन्नाः भवन्ति। अंतःकरणगता या अविद्या वर्तते सा एव तुर्गादिरूपेण परिणमते। अविद्यायाः परिणामभूताः तुर्गादयः। तत्र अविद्यायाः तुर्गादिरूपेण परिणामे संस्कारः तुर्गादीनां जाग्रदवस्थायाम् अनुभवजन्यः यः संस्कारः वर्तते स सहयोगी भवति। एवं संस्कार सहकृता विद्या तुर्गादि रूपेण तत्र परिणमते। सा अविद्या या अस्ति तस्याः सहायकः संस्कारः जाग्रदवस्थायाम् इदमाकार वृत्त्या जनितः अस्ति। अतः अयम् अश्वः अत्र अहम् उपविष्टः अहं यात्रां करोमि इति स्वप्नेपि अनुभूयते। तो यथा स्वप्नगताः तुर्गादयः साक्षिणा एव भाष्यन्ते तथैव विभावादयोऽपि अंतःकरण धर्माः भवन्ति। तेपि तत्रैव उत्पद्यन्ते। यतो हि शकुन्तलादीनां तत्र संस्कारः भवति। अतः जाग्रदवस्थायां शकुन्तलादि ज्ञानं यदस्ति शकुन्तलाद्याकारा या वृत्तिः वर्तते चित्तवृत्तिः तया जन्यः संस्कारः अस्ति। तत् संस्कार सहकृता तत्संस्कार सध्रीचीना अविद्या विभावादि रूपेण तत्र शकुन्तलादि रूपेण परिणमते। तो यथा स्वप्नतुर्गादयः साक्षिणा एव भास्याः तथा विभावादयः। एवं स्वप्नावस्थायां तुर्गादीनां साक्षी भाष्यत्वम् अत्र दृष्टांत रूपेण प्रतिपादितम्। स्वप्नतुर्गादयः दृष्टान्तभूताः सन्ति, दार्ष्टान्तिकाः विभावादयः सन्ति। पुनः अग्रे जाग्रदवस्थायामपि
यत्र भ्रमः भवति रंगे रजतम यत् भवति सुक्तिकायां रजतम यत् भवति तद रजतम साक्षिणा एव वस्तुतः भासितं भवति इति जाग्रद अवस्थायाः दृष्टान्तः अस्ति। तत्र एवं भवति वेदांत सिद्धान्तः वदति यत् सुक्ति देशे अंतःकरणस्य वृत्तिः गच्छति। अतः अंतःकरण वृत्त्या तत्र अंतःकरण वृत्त्या तत्र सुक्तिकायां चैतन्यांशस्य आवरकं यद्ज्ञानं वर्तते तत् नास्यते। सुक्तौ अज्ञानं भवति, सुक्तित्वा कारम वर्तते अज्ञानम। तो सुक्तित्वाकाराय विद्या अथवा सुक्तित्वाकारम यत् सुक्तौ वर्तते अज्ञानम तदेव अज्ञानम रजत रूपेण परिणमते। एवं सुक्तौ अनिर्वचनीयस्य रजतस्य उत्पत्तिः भवति। तत्र सुक्तौ सुक्तित्वाकारा या अविद्या वर्तते सा रजत रूपेण तदा एव परिणता भवति यदा तत्र रजतस्य संस्कारः सहयोगी भवति। एवं नेत्रे काचकामलादयः केचन दोषाः भवन्ति। तो दोष विशिष्टं दूषितं चक्षुः यद् भवति तद्दूषित चक्षुर्द्वारा अंतःकरणं सुक्ति देशे गच्छति। एवं सत्यभूतं रजतं यत् पूर्वम् अनुभूतं तस्य संस्कारः अपि अंतःकरणे भवति। अतः तत्र तेन संस्कारेण संस्कृता अविद्या या वर्तते एवं दूषित नेत्र निर्गत विशिष्टा या सुक्ति ही वर्तते तत्र वर्तमाना अविद्या रजत रूपेण परिणमते। सर्वथा अविद्यमानस्य अर्थस्य ज्ञानं न भवति। सुक्तिकायां रजतं प्रतीयते, अतः रजतस्य उत्पत्तिः तत्र स्वीक्रियते। तो अविद्या परिणामभूतः स रजत पदार्थः तत्र भवति। एवं सुक्तिनिष्ठा अविद्या रजत रूपेण
परिणता भवति। तत्र अंतःकरणद्वारा साक्षी चैतन्यम अपि तत्र गत्वा विषयावच्छिन्न चैतन्येन अभिन्नं भवति। तत्रापि सुक्तिकायां विद्यमानस्य रजतस्य साक्षिणा एव भाष्यत्वं भवति, साक्षिणा एव तत्र प्रकाश्यमानत्वं भवति। सुक्तिका रूपे विषये उत्पन्नम यद वर्तते रजतम तद रजतम साक्षी चैतन्ये एव अध्यस्तम, यतो हि विषयावच्छिन्नं तत्र चैतन्यं यत् वर्तते तत्र साक्षी चैतन्यस्यापि गमनेन अभेदः भवति। एवं सुक्तिकानिष्ठं रजतम अथवा रंगगतम रजतम यथा जाग्रत कालेपि साक्षिणा एव भाष्यं बोध्यं भवति, तथैव विभावादयः अपि अंतःकरणधर्मत्वेन साक्षिणा एव भाष्याः प्रकाश्याः भवन्ति। तदेव उक्तं विभावादीनामपि स्वप्नतुर्गादीनाम् इव रजतरंगादीनाम् इव साक्षीभाष्यत्वम् अविरुद्धं वर्तते। इत्थं रत्यादयः अपि अंतःकरणे भवन्ति, एवं विभावादयः अपि अंतःकरणे एव भवन्ति। अतः अंतःकरणधर्मत्वेन विभावादीनामपि साक्षिणा एव प्रकाश्यमानत्वं स्वीक्रियते। एवं भग्नावर्णया चिता साक्षात् विभाव संबलितः विभावादि संबलितः स्थायी भावः रसः भवति इति अभिप्रायः भवति। एवं अग्रिमः ग्रन्थः वर्तते रस पदार्थः अयं यः अस्ति स रस पदार्थः विशिष्टः अस्ति, सखंडः वर्तते, अखंडः रस पदार्थः नास्ति। रसपदेन किं बोद्धव्यं तब भग्नावरणचिद विशिष्टः स्थायी भावः चिता प्रकाश्यमानः प्रकाश्य प्रकाशक भावः संबंधः। अतः भग्नावरणचिद विशिष्टः रत्यादि रसः। अतः न केवलः रत्यादि रसः, न केवला भग्नावरण चिद रसः, अपितु भग्नावरण चिद विशिष्टः रत्यादि रस पदार्थः उच्यते। अत्र विभावादि चर्वणया चिद्गतस्य आवरकस्य आनंदांशावरकस्य ज्ञानस्य जस्य अज्ञानस्य नाशः स्वीकृतः तद् अज्ञानं तूलम अज्ञानं वर्तते।
अविद्या या वर्तते अज्ञानं वर्तते तद्वेदांत दिशा द्विधा भवति। एका मूला विद्या वर्तते, एका अपराः तूला विद्याः सन्ति। मूला विद्या तु एका एव अस्ति, किन्तु तूला विद्याः अनेकाः सन्ति। एताः तूला विद्याः मूला विद्यायाः एव प्रकार विशेषाः। मूला विद्या कृतस्य आवरणस्य भंगः ब्रह्म साक्षात्कारेणैव भवति, तदा तु मुक्तिः भवति। किन्तु रसास्वाद काले विभावादि चर्वणया तूला विद्या या वर्तते तत्कृतम् एव आवरणं भज्यते इति विशेषः वर्तते। अतएव सहृदयः मुक्तः न भवति। एवं रसपदार्थः विशिष्टः अस्ति। अत्र रसः यः वर्तते तत्र व्यवहारः भवति। रसः उत्पन्नः, रसः विनष्टः। तो एतादृशः रसपदार्थः यः वर्तते, चिद्रूपः रसः, चिद्विशिष्टः स्थायी भावरूपः, चिता प्रकाश्यमानः भग्नावरणया चिता प्रकाश्यमानः रसः यः अस्ति, तत्र उत्पत्तेः विनाशस्य च आरोपः भवति। वस्तुतः न उत्पत्तिः अस्ति न विनाशः वर्तते। रत्यादि रूपः अंशः संस्कार रूपेण तत्रैव भवति। एवं चित्तो नित्या वर्तते एव। अतः उभयोः अंशयोः एवं तत्र वर्तमानत्वात् तत्र उत्पत्ति विनाशः यः अस्ति स उपचरितः अस्ति, आरोपितः। यथा अंधकारे कदाचन प्रदीपः यदा उत्पद्यते तदा घटः प्रकाशितः भवति, तदा व्यवहारः लक्षणया भवति घटः उत्पन्नः। किन्तु व्यंजकः प्रदीपः यदा निर्वाणः शान्तिं प्राप्तः नष्टः तदा घटो नष्टः इति व्यवहारः भवति। तो प्रदीपगतः यः वर्तते विनाशः, या वर्तते उत्पत्तिः, सा घटे उपचर्यते। इत्थम् अत्र विभावादि चर्वणा यावत् भवति, सहृदयः यावत् विभावादीनां चर्वणां करोति, पुनः पुनः भावनां करोति, तावदेव आवरणभंगः भवति। इत्थम् आवरणभंगः यः वर्तते अथवा विभावादि चर्वणा या वर्तते तस्याः उत्पत्तिः भवति एवं तस्याः एव विनाशः भवति। सहृदयः कदाचित् विभावादीन् चर्वयति, कदाचिन्न, या चर्वणा भावना विनष्टा भवति। एवं आवरणभंगः अपि विभावादि चर्वणया उत्पन्नः भवति, नष्टश्च भवति। तो विभावादि चर्वणा गता या उत्पत्तिः वर्तते,
विभावादि चर्वणागतः यह विनाशः वर्तते स एव रसे उपचर्यते आरोप्यते अतः व्यवहारः भवति उत्पन्नः रसः विनष्टः रसः। वस्तुतः उत्पत्तिः विनाशश्च विभावादि चर्वणायाः भवति अथवा आवरणभंगः विभावादि चर्वणया जन्यते आवरणभंगः। तो यावत् विभावादि चर्वणा भवति तावदेव आवरणभंगः भवति। अतः आवरणभंगः उत्पन्नः आवरणभंगः एव विनष्टः भवति तर्हि आवरणगतः यः वर्तते विनाशः उत्पत्तिः वा सा एव रसे उपचर्यते। एवं विभावादि चर्वणागतौ उत्पत्ति विनाशौ अथवा आवरण भंगगतौ उत्पत्ति विनाशौ गृहीत्वा व्यवहारः भवति उत्पन्नः रसः विनष्टः रसः इति। अतः अग्रे उच्यते विभावादि चर्वणायाः आवरण भंगस्य वा उत्पत्ति विनाशाभ्याम उत्पत्ति विनाशौ रसे उपचर्येते आरोप्येते। तत्र दृष्टान्तः दीयते वर्ण नित्यतायामिव व्यंजक ताल्वादि व्यापारस्य गकारादौ वर्ण नित्यतायां यथा व्यंजक ताल्वादि व्यापारस्य उत्पत्ति विनाशाभ्याम गकारादौ वर्णे उत्पन्नः गकारः विनष्टः गकारश्च इति प्रयोगः भवति। मीमांसक मते वर्णात्मकाः ये शब्दाः सन्ति ते नित्याः सन्ति किन्तु तेषां सर्वदा उपलब्धिः न भवति यतो हि प्रदीपवत् व्यंजकः यः वर्तते ध्वनिः व्यंजकः यः वर्तते कंठताल्वादि व्यापारः तो कंठताल्वादि व्यापारः यदा भवति तदा गकारस्य नित्यस्य गवर्णस्य उपलब्धिः श्रावण प्रत्यक्षं भवति। यदा ताल्वादि व्यापारः विनष्टः भवति तदा गकारस्य उपलब्धि न भवति विनाशः भवति। इत्थं यः व्यवहारः वर्तते गकारः उत्पन्नः गकारः विनष्टः तो अयं व्यवहारः वस्तुतः लाक्षणिकः वर्तते वास्तविकः नास्ति यतो हि नित्येषु गकारादि वर्णेषु उत्पत्तेः विनाशस्य च संबंधः न भवति। एवं व्यंजक धर्मः यः वर्तते विनाशः उत्पत्तिश्च स एव गकारादौ वर्णे आरोप्यते। इत्थं व्यंजक ताल्वादि व्यापारस्य अथवा व्यंजक ताल्वादि व्यापारजन्यः
यह ध्वनि ही अस्ति स ध्वनि एव उत्पद्यते विनश्यते विनश्यति। यदा ताल्वादि व्यापारः भवति तदा ध्वनि उत्पद्यते, यदा न भवति तदा न उत्पद्यते। तर्हि यथा गकारादौ व्यंजक ताल्वादि व्यापार निष्ठयोः अथवा ताल्वादि व्यापार जन्य ध्वनि निष्ठयोः उत्पत्ति विनाशयोः आरोपः भवति गकारादौ, तथैव विभावादि चर्वणायाः अथवा विभावादि चर्वणागतौ यो उत्पत्ति विनाशो अथवा विभावादि चर्वणाजन्ये आवरण भंगे विद्यमानो यो उत्पत्ति विनाशो तयोः रसे आरोपः भवति, उत्पन्नः रसः विनष्टः रसः इति व्यवहारः भवति। यथा उत्पन्नः गकारः विनष्टः गकारः। एवं अत्र नित्यः वर्णः गकारादिः दृष्टान्तीकृतः। अत्र विभावादीनां दृष्टान्तः अस्ति ताल्वादि व्यापारः, व्यंजक ताल्वादि व्यापारः। आवरणभंगस्य दृष्टान्तः ध्वनिः वक्तुं शक्यते, व्यापारजन्यः ध्वनिः। यथा विभावादि चर्वणाजन्यः आवरणभंगः भवति तथैव व्यंजकत्वाल्वादि व्यापारजन्यः ध्वनिः यः वर्तते स आवरणभंगस्य दृष्टान्तः इति वक्तुं शक्यते। यद्यपि वर्णेषु तत्रापि कवर्गे ककारः आदौ वर्तते, अतः ककारादौ इति वक्तव्यं समीचीनं भाति, किन्तु पंडितराजः ककारस्य स्थाने गकारं प्रयुङ्क्ते। तत्र कारणं मन्ये कि गंगा या वर्तते तस्य गंगायाः अयं भक्तः, अतः गंगा इति ग अक्षरं तत्पवित्रं मनुते। अस्य पुत्रः अपि गंगाधरः आसीत्, यः बाल्ये मृतः इत्यपि जनश्रुतिः अस्ति। अतः गवर्णेन सह अस्य विशेष संबंध विशेषः वर्तते, अतएव गकारादौ इति उक्तम्। यद्यपि ककारादौ इति वक्तव्यम् आसीत्। तो वर्ण नित्यतायाम् इव व्यंजक ताल्वादि व्यापारस्य गकारादौ, वर्ण नित्यतायाम् यथा व्यंजक ताल्वादि व्यापारस्य उत्पत्ति विनाशाभ्याम उत्पत्ति विनाशो गकारादौ उपचर्येते, तथैव विभावादि चर्वणायाः आवरण भंगस्य वा उत्पत्ति विनाशाभ्याम उत्पत्ति विनाशो रसे उपचर्येते आरोप्येते इति उक्तम्। तदेव उच्यते स्थायी तु सदा तिष्ठति। अतः सस्थायी कदाचित् प्रकाशते कदाचित् न प्रकाशते। आवरण भंगस्य अवधि अस्ति विभावादि चर्वणा। यावत् विभावादि चर्वणा भवति तावदेव आवरण भंगः भवति। यदा विभावादि चर्वणा निवृत्ता भवति तदा यः प्रकाशकः वर्तते
चैतन्यम यत् प्रकाशकम अस्ति चित् या अस्ति सा तु तूला विद्यया आवृता भवति, अतः प्रकाशनम न भवति। तदेव उच्यते विभावादि चर्वणावधित्वात् आवरणभंगस्य। विभावादि चर्वणा एव अवधि वर्तते, सीमा वर्तते, यस्य स आवरणभंगः भवति। तो आवरणभंगः यः अस्ति तस्य विभावादि चर्वणावधित्वात् निवृत्तायां तस्यां विभावादि चर्वणायां निवृत्तायां सत्यां विभावादि चर्वणायां विनष्टायां सत्यां प्रकाशस्य आवृतत्वात् प्रकाशः यः वर्तते प्रकाशरूपा स्वप्रकाश रूपा या चिति अस्ति तस्याः प्रकाशस्य चैतन्यस्य आवृतत्वात् तूला विद्यया आच्छादितत्वात् अंतःकरणे विद्यमानः अपि स्थायी न प्रकाशते। इत्थम् अत्र विभावादि चर्वणां यावदेव आवरणभंगः तावदेव अंतःकरण धर्मस्य स्थायी भावस्य प्रकाशनम् इति प्रतिपादितम्। अत्र यद्वा इत्यनेन अन्यदपि उच्यते कि यद्वा विभावादि चर्वणा महिम्ना सहृदयस्य निज सहृदयता वशोन्मिषितेन तत्तत् स्थाय्युपहित स्वरूपानंदाकारा समाधौ इव योगिनः चित्तवृत्तिः उपजायते। अत्र रसस्वरूप विषये तत्र उच्यते कि रसकाले सहृदयांतःकरणस्य एका वृत्तिः भवति व्यापारः। सहृदयस्य चित्तवृत्तिः एका उत्पद्यते। सा चित्तवृत्तिः या अस्ति सा कीदृशी अस्ति तर्हि उच्यते तत्तत् स्थाय्युपहित स्वरूपानंदाकारा। तैः तैः स्थायी भावैः रत्यादिभिः स्थायी भावैः उपहितः यः वर्तते स्वरूपम् आनन्दः। चितः जीवस्य प्रमातुः स्वरूपम् आनन्दः अस्ति। चित् सत्चित् आनन्दः यः वर्तते तदेव ब्रह्म उच्यते। तदेव अंतःकरणेन उपहितं भवति। तदा साक्षी चैतन्यम् उच्यते। तदेव अंतःकरणेन विशिष्टं यदा भवति तदा तदेव प्रमात्री चैतन्यम् उच्यते। एवं इंद्रिय प्रणालिकया यदा दंडाकाराय अंतःकरणस्य वृत्ति भवति बहिर्देशे अंतःकरणस्य गमनं भवति तर्हि दंडाकारा वृत्तिः एव प्रमाणम् उच्यते। एवं प्रमाणेन अवच्छिन्नं चैतन्यम् अपि प्रमाण चैतन्यं तदेवास्ति। एवं विषय देशे घटपटादयः ये विषयाः सन्ति तैः अवच्छिन्नं यत् चैतन्यं वर्तते तदेव अस्ति।
तर्हि आनन्दः यः वर्तते सस्वरूपं वर्तते। तो चित्तवृत्तौ चित्तवृत्तिः या भवति सा आनन्दाकारा तत्र भवति, आनन्दरूपतां दधाति, आनन्दरूपेण परिणमते। कीदृशस्य आनन्दस्य रूपेण सा चित्तवृत्तिः भवति, तर्हि उच्यते स्वरूपभूतम् इदं सुखं, स्वरूपभूतः अयम् आनन्दः वर्तते। विषयजन्याः ये सुखादयः ये सन्ति आनन्दाः ते स्वरूपभूताः वस्तुतः न सन्ति। तत्रापि अनुकूलेषु पदार्थेषु स्वरूपभूतस्य आनन्दरूपस्य आत्मनः सम्बन्धादेव सुखस्वरूपता भवति। तो अत्र रसास्वादकाले स आनन्दः यः भवति स केवलः आनन्दः, केवलानन्दाकारा वृत्तिः न भवति, अपितु तत्तत् स्थायी उपहिता, उपहितः तैः तैः स्थायिभिः एवं तत्तत्पदेन विभावानुभाव व्यभिचारिणः अपि ग्राह्याः। तो विभावानुभाव व्यभिचारी विशिष्टाः ये ते स्थायिनः सन्ति, तैः विशिष्टः स्वरूपभूतः यः वर्तते आनन्दः, स आनन्दः एव आकारः यस्याः अस्ति, सा स्वरूपानन्दाकारा चित्तवृत्तिः तदानीम् उदेति। एतादृशी चित्तवृत्तिः कथम् उदेति, तर्हि उच्यते विभावादि चर्वणा महिम्ना। विभावादीनाम् एतन्माहात्म्यं यत्तेषां चर्वणया ईदृशी स्वरूपभूतानन्दाकारा चित्तवृत्तिः उत्पद्यते। चित्तवृत्तौ आनन्दः भासते, यः आनन्दः स्वरूपभूतः अस्ति, केवलः आनन्दः स नास्ति, अपितु तैः तैः स्थायी भावैः उपहितः स आनन्दः भवति। तो एतादृशानन्दाकारा चित्तवृत्तिः विभावादि चर्वणायाः महिम्ना भवति। न तु अकाव्यीयाः ये पदार्थाः घटपटादयः ये लोके सन्ति, तेषां चर्वणया एतादृशी चित्तवृत्तिः न उत्पद्यते। तो विभावादीनां चर्वणायाः आस्वादस्य, चर्वणा अर्थात् भावनायाः महिम्ना महत्वेन पुनः अत्र उच्यते सहृदयस्य निज सहृदयता वशोन्मिषितेन। सहृदये सहृदयता भवति, तो सहृदयता कारणात् एतादृशः विभावादि चर्वणा महिमा भवति। तो सहृदयस्य निज सहृदयता वशेन उन्मीषितेन विभावादि चर्वणा महिम्ना तत्तस्थाय्युपहित स्वरूपानंदाकारा चित्तवृत्ति उत्पद्यते। सा चित्तवृत्ति कीदृशी भवति, तर्हि योगिनः इव, योगिनः यथा समाधौ योगिनः इव, समाधौ यथा योगिनः चित्तवृत्ति भवति। अत्र समाधिः द्विविधः भवति, सविकल्पकः निर्विकल्पकश्च। तत्र निर्विकल्पक समाधि यत्र समाधिपदेन ग्रहीतुं न शक्यते, यतोहि अत्र
सहृदयस्य या चित्तवृत्तिः भवति तत्र स्थायी अपि भाषते, विभावादयः अपि भाषन्ते। अतः एष समाधिः सविकल्पकः एव भवितुम् अर्हति। निर्विकल्पकः समाधिः यह भवति, तो निर्विकल्पक समाधिस्तु सा चित्तवृत्ति भवति या ब्रह्म मात्राकारा भवति, स्थायी विभावाद्याकारा न भवति। स्थायी विभावादिभिः किरमीरिता विचित्रा सा चित्तवृत्तिः न भवति। अतः समाधौ इव इत्यस्य अर्थः सविकल्पक समाधौ यथा योगिनः चित्तवृत्तिः भवति कि सविकल्पके समाधौ यथा ध्येयस्य ध्येयाः वा अनेके विशिष्टाः पदार्थाः तत्र प्रतीयन्ते, वै तत्र ब्रह्ममात्राकारा चित्तवृत्तिः न भवति। अतः योगिनः समाधौ सविकल्पके समाधौ यथा चित्तवृत्ति उत्पद्यते तथैव विभावादि चर्वणा महिम्ना रत्यादिभिः विशिष्टा आनंदाकारा चित्तवृत्तिः उत्पद्यते। ईसा चित्तवृत्तिः या अस्ति सा रसः वर्तते इत्यपि अत्र स्वीकर्तुं शक्यते। अत्र सहृदयस्य सहृदयता तत्र कारणीभूता भवति। इत्थम् एतादृशी चित्तवृत्तिः लोकदृष्ट्या सामान्य शब्देन किं वक्तुं शक्यते, तो तन्वयी भवनम् इति यावत्। तन्मयी भावः तत्स्वरूपी भावः, यथा कञ्चित् देवं ध्यायति देवीं वा ध्यायति तदतिरिक्तं किमपि न ध्यायति, विगलित वेद्यांतरता तत्र भवति, अन्यत् वेद्यं सकलं विगलितं भवति, ध्येयमात्रं तत्र भवति। तथैव अत्र विभावानुभावेभ्यः स्थायिभ्यश्च भिन्नं किमपि तत्र वेद्यं न भवति। अतः विगलित वेद्यांतरम् आनंदम् इति प्रतिपादितम् अस्ति रसस्य विषये कि विगलित वेद्यांतरः अयम् आनन्दः वर्तते। वेद्यं तु अत्र भवति, विभावादयः स्थायिनश्च वेद्याः भवन्ति, किन्तु तद् भिन्नं वेद्यं ज्ञेयं न भवति। ईदृशी चित्तवृत्तिः उच्यते। अत्र लाघवम् उक्तं यद्वा इति कि मध्ये व्यापार कल्पनजन्यं लाघवम् अस्ति, व्यापारद्वयम् अत्र कल्पनीयं न भवति।